శ్రీ సాయి పెంజర్ల రమాదేవి ఛానల్ వీక్షిస్తున్న వారందరికీ హృదయపూర్వక నమస్కారాలు అదాంగ పూజ ఈ క్రింది మంత్రాలను చదువుతూ సిద్ధంగా ఉంచుకున్న పువ్వులను భక్తితో గణపతి పాదాల చెంత ఉంచుతూ ఉండాలి ఓం శ్రీ గణేశాయ నమః పాదౌ పూజయామి श्री एकदन्ताय नमः गुल्फौ पूजयामि ॐ श्रीशूर्पकर्णाय नमः जानुनी पूजयामि ॐ विघ्नराजाय नमः जङ्गे पूजयामि ॐ श्री अकवाहनाय नमः ओरुं पूजयामि ॐ श्री हेरम्बाय नमः कटिं पूजयामि ी लम्बोदराय नमः उदरं पूजयामि ॐ श्रीगणाताय नमः नाभिं पूजयामि ॐ श्रीगणेशाय नमः जानुनी पूजयामि ॐ श्रीस्थूलकण्ठाय नमः कण्ठं पूजयामि श्रीस्कन्दाग्रजाय नमः स्कन्दौ पूजयामि ॐ श्रीपाशुहस्ताय नमः हस्तौ पूजयामि ॐ श्रीगणवक्रताय नमः वक्रतं पूजयामि ॐ श्रीविघ्नहन्त्रे नमः नेत्रें पूजयामि ॐ श्रीशूर्पकर्णाय नमः कर्णौ पूजयामि ॐ पालचन्द्राय नमः ललाटं पूजयामि ఓం సర్వేశ్వరాయ నమ శిరం పూజయామి ఓం శ్రీ విఘ్నరాజాయ నమ సర్వాంగ్యాన్ని పూజయామి తర్వాత ఏక విశాంతి పత్రి పూజ చేసుకోవాలి మనము సమకూర్చుకున్న ఇరవై ఒక్క ఆకును ఒక్కొక్క నామానికి ఒక్కొక్క ఆకును గణపతికి ఇరువైపులా పెట్టుచు ुण्डालि ॐ सुमकाय नमः माची पत्रं पूजयामि ॐ गणेशाय नमः पत्रं पूजयामि ॐ श्री उमापुत्राय नमः बिल्वपत्रं पूजयामि ॐ गजाननाय नमः युग्म पत्रं पूजयामि ॐ श्री हरसूनवे नमः दत्तूरपत्रं पूजयामि ॐ श्री लम्बोदराय नमः बदरीपत्रं पूजयामि ॐ श्रीगुहा गुह, गुहाग्रजाय नमः अपमार्गपत्रं पूजयामि ॐ श्रीगजकर्णकाय नमः तुलसीपत्रं पूजयामि ॐ श्री एकदन्ताय नमः चूतपत्रं पूजयामि ॐ विकटाय नमः करवीरपत्रं पूजयामि ॐ भिन्नदन्ताय नमः विष्णुक्रान्तपत्रं पूजयामि ॐ वटवे नमः दाडिमीपत्रं पूजयामि ॐ सर्वेश्वराय नमः देवदारुपत्रं पूजयामि ॐ पालचन्द्राय नमः मरुवकपत्रं पूजयामि ॐ हेरम्बाय नमः सिन्धुवारपत्रं पूजयामि ॐ शूर्पकर्णाय नमः जाजीपत्रं पूजयामि ॐ सुराग्रजाय नमः गण्डकीपत्रं पूजयामि ॐ विभवक्रताय नमः शमीपत्रं पूजयामि ॐ श्रीविनायकाय नमः अश्वत्थपत्रं पूजयामि ॐ श्रीसुरसेविताय नमः अर्जुनपत्रं पूजयामि ॐ श्रीकपिलाय नमः अर्कपत्रं पूजयामि ॐ श्रीगणेश्वराय नमः एकविशन्तिपत्राणि पूजयामि गणपति अष्टोत्तरशतनाम पूजा ॐ श्री गण गणनाथाय नमः ॐ श्री गणाध्यक्षाय नमः ॐ श्री विघ्नराजाय नमः ॐ श्री विनायकाय नमः ॐ द्वैमातुराय नमः ॐ श्री द्विमुखाय नमः ॐ श्रीप्रमुखाय नमः ॐ श्री सुप्रदीपाय नमः ॐ श्रीसुमुखाय नमः ॐ श्रीसुखनिधये नमः ॐ श्रीगजाननाय नमः ॐ श्रीगणाध्यक्षाय नमः ॐ श्रीविघ्नराजाय नमः ॐ श्रीविनायकाय नमः ॐ श्रीद्वैमातुराय नमः ॐ श्रीमहाफलाय नमः ॐ श्री हैरम्बाय नमः ॐ श्रीलम्बजटराय नमः ॐ श्री हस्वग्रीवाय नमः ॐ श्रीगुहाग्रजाय नमः ॐ श्रीमदोत्कटाय नमः ॐ श्रीमन्त्रिणे नमः ॐ श्री महावीराय नमः ॐ श्रीमङ्गलस्वरूपाय नमः ॐ श्रीप्रथमाय नमः ॐ श्रीप्रथमाय नमः ॐ श्रीप्राज्ञाय नमः ॐ श्रीविघ्नकर्त्रे नमः ॐ श्रीविघ्ननेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ श्रीवाक्पतये नमः ॐ श्रीशृङ्गारिणे नमः ॐ आश्रितवत्सलाय नमः ॐ श्रीशिवप्रियाय नमः ॐ श्रीशीघ्रकारिणे नमः ॐ श्रीशाश्विताय नमः ॐ श्रीभवाय नमः ॐ श्री बलोत्तीताय नमः ॐ श्री भावात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ पूष्णे नमः ॐ श्री श्रीप्रभवे नमः ॐ श्री पुष्कराक्षिप्ताय नमः ॐ श्री अग्रगण्याय नमः ॐ श्री अग्रपूज्याय नमः ॐ श्री अग्रग्रामिणे नमः ॐ नेत्रकृते नमः सर्वोपन्यासाय नमः ॐ सर्वकर्त्रे नमः ॐ सर्वनेत्राय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ श्रीपञ्चहस्ताय नमः ॐ श्री पार्वतीनन्दनाय नमः ॐ श्रीकुबेराय नमः ॐ श्री अक्षोभ्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ श्रीप्रमोदाय नमः ॐ श्री मोदकप्रियाय नमः ॐ श्री श्रीकान्तिमते नमः ॐ श्री श्रीधृतिमते नमः ॐ श्री कामिने नमः ॐ कपितफलप्रियाय नमः ॐ श्री ब्रह्मचारिणे नमः ॐ श्री ब्रह्मरूपिणे नमः ॐ श्री ब्रह्मविद्यादिविभवे नमः ॐ जिष्णवे नमः ॐ श्रीविष्णुप्रियाय नमः ॐ श्रीभक्तजित ॐ श्रीभक्तजीविताय नमः ॐ श्रीजितमन्मदाय नमः ॐ श्री ऐश्वर्यकारणाय नमः ॐ श्री ज्यायसे नमः ॐ श्री यक्षकिन्नरसेविताय नमः ॐ श्री गङ्गासुताय नमः

ॐ अव्यक्ताय नमः ॐ श्री अप्राकृतपराक्रमाय नमः ॐ श्री सत्यधर्मिणे नमः ॐ श्री शक्त्यै नमः ॐ सरसाम्बुनिधये नमः ॐ श्रीमहेशाय नमः ॐ दिव्याङ्गाय नमः ॐ श्रीमणिकिङ्कणिमेकलाय नमः ी समस्तदेवतामूर्तये नमः ॐ नमः ॐ श्रीसततोदिताय नमः ॐ नमः ॐ विश्वेश्वराय नमः ॐ विश्वरक्षाकृते नमः ॐ श्रीकल्याणगुरवे नमः ॐ श्री उन्मत्तवेशाय नमः ॐ परजिते नमः ॐ जगदाधाराय नमः ॐ श्री सर्वैश्वर्यप्रदाय नमः ॐ श्री आक्रान्तचिदचित्प्रभवे नमः ॐ श्री एकदन्ताय नमः ॐ श्री विघ्नेश्वराय नमः ॐ श्रीकाणिपाकपरसिद्धिविनायकने नमः వినాయక అష్టోత్తర శతనామ పూజం సమర్పయామి దీపాలు వెలిగించి అగర్బత్తిలు వెలిగించి చక్కగా పుష్పాలు కానీ పసుపు కానీ కుంకుమ కానీ అక్షంతలు కానీ కొద్ది కొద్దిగా వేస్తూ పైనే తెలిపిన నామాలను పలకండి గణపతి షోడశోపచార పూజ చేయండి ఫస్ట్ తర్వాత గణపతి ఏక విశాంతి పత్ర పూజ చేయండి ఆ తర్వాత గణపతి అష్టోత్తర శతనామావళి చేయండి తర్వాత చక్కగా గణపతికి అగర్బత్తీలు వెలిగించి చూపియండి దీపాన్ని చూపియండి తర్వాత మీరు సిద్ధంగా ఉంచుకున్న నైవేద్యాలన్నీ సమర్పించండి టెంకాయ కొట్టండి తాంబూలం సమర్పించండి ఒక మూడు తమలపాకులు రెండరటిపళ్ళు ఒక్కలు దక్షిణ సమర్పించండి తర్వాత హారతి ఇవ్వండి తర్వాత మంత్రపుష్పం ఇవ్వండి తర్వాత ఆత్మ ప్రదక్షిణ నమస్కారం చేసుకోండి తర్వాత గుంజిళ్ళు తీయండి జై గణేష